संस्कृतस्य कृते जीवन भारतस्य कृते यजन। आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे भारतमातरम्। अयि संस्कृत संस्कृति संरक्षकाः कर्तव्यपरायणाः प्रियाः वार्तावली वीक्षकाः सुसंस्कृतस्य एतस्य कार्यक्रमस्य 5,500तमाङ्के भवतां भवतीनां च प्रणतिपूर्वकम् अभिवादनं स्वागतं च करोमि। एषः अहं गवीश द्विवेदी। प्रतिक्रियार्थं सर्वतन्त्र स्वतन्त्रेभ्यः वीक्षकेभ्यः किञ्च संस्कृतवीरेभ्यः ममापि सन्तु अभिनन्दनानि। अहमस्मि लता वशिष्ठः। लते, संस्कृतवीराः विद्वांसः आचार्याः वा ननु राष्ट्राय उपयोगिनः भवन्ति? कथं नहि, कस्यापि राष्ट्रस्य प्राणभूतः भवति तस्य राष्ट्रस्य परामर्शदाता राजगुरुः वा। महावीरचरिते भवभूतिना अपि अयं विषयः प्रतिपादितः। एवं तर्हि सुभाषितरूपेण ततः एव पद्यविशेषमेकम् अत्र प्रकाशयामः। न तस्य राष्ट्रं व्यथते न रिष्यति न जीर्यति त्वं विद्वान् ब्राह्मणो यस्य राष्ट्रगोपः पुरोहितः राष्ट्रगोपः पुरोहितः। जिस शासक का परामर्शदाता गुरु, विद्वान एवं राष्ट्र का शुभ चिंतक होता है, उसका राष्ट्र न तो कभी दुखी होता है, न कभी क्षतिग्रस्त होता है और न ही कभी क्षीण होता है। The ruler whose advisor is learned, wise, and devoted to the nation never sees his nation unhappy, harmed, or weakened. शोभनं सुभाषितम्। दर्शकाः, आचरितः अस्माभिः संस्कृतसप्ताहः, स्वातन्त्र्यदिवसः च विविधकार्यक्रमाः एतस्मिन् प्रसङ्गे समजायन्त। एतेन सहैव देशविदेशेषु अन्यविधाः कार्यक्रमाः, घटनाः वा अभवन्। घटितासु सर्वासु काश्चन चिताः घटनाः वार्तारूपेण प्रवाहस्वरेण इह प्रस्तुमः प्रवाहि वार्ताक्रमे। अवलोकयामः तावत्। देशेन सोत्साहं समचरितः 79तमः स्वतन्त्रता दिवस समारोहः। एतदवसरे प्रधानमन्त्री नरेन्द्र मोदी रक्तदुर्गतः त्रिवर्णध्वजम् उत्तोलितवान्। विकसितशक्त्यात्मनिर्भराधुनिक भारतस्य प्रारूपं च उपस्थापितवान् असौ। स्वतन्त्रता दिवसमुपलक्ष्य राष्ट्रपतिपदासीना द्रौपदी मुर्मुः च समरस्मारके हुतिङ्गतेभ्यः वीरभटेभ्यः श्रद्धाञ्जलिं समर्पितवती। राज्येषु अपि सविशेषम् अवलोकितं गतः स्वतन्त्रता दिवस समारोहस्य उत्साहः। केन्द्रीयमन्त्रिणः, मुख्यमन्त्रिणः, लोकसभाध्यक्षाः, अन्ये च गणमान्याः त्रिवर्णध्वजम् उत्तोलितवन्तः। विदेशेषु अपि भारतीयैः समाचरितः स्वतन्त्रता दिवस समारोहः। संसदेभ्यः दिल्ल्यां नवनिर्मितं 84,100-संख्यायुतं बहुस्तरीयावासपरिसरम् उद्घाटितवान् प्रधानमन्त्री नरेन्द्र मोदी। अपरत्र बेंगलुरु नगरे जाते कार्यक्रमे वन्दे भारत एक्सप्रेस इत्याख्यानि 3 रेलयानानि हरितध्वजप्रदर्शनपुरस्सरं प्रवर्तितवान् प्रधानमन्त्री। नागालैंड राज्यस्य राज्यपालस्य 80-वर्षीयस्य थिरुला गणेशन इत्येतस्य अभवत् निधनं। राष्ट्रपतिना अथ प्रधानमन्त्रिणा ला गणेशन इत्येतस्य निधने प्रकटितः शोकः। भारतयात्रायां समागतः दक्षिण कोरिया देशस्य विदेशमन्त्री चो ह्यून् इत्येषः विदेशमन्त्रिणं डॉक्टर एस जयशंकरं सम्मिल्य उभयोः देशयोः मध्ये द्विपक्षीयाः चर्चाः कृतवान्। चो ह्यून् इत्येतस्य एतया यात्रया उभयोः देशयोः मध्यगताः सम्बन्धाः भूयोऽपि सुदृढाः भवेयुः इति अनुमीयमानम्। ट्रम्प पुतिन इत्येतयोः मध्ये अलास्का इत्यत्र त्रिहोरात्मकं शिखरोपवेशनं समाचरितं। साम्प्रतमपि यूक्रेन संघर्षविरामविषये सहमतिः नैव सञ्जाता। सर्वेषु राज्येषु अथ देशस्य विभिन्नेषु संस्थानेषु संस्कृतसप्ताहाचरणं सुसम्पन्नम्। एतस्मिन् क्रमे संस्कृतस्य प्रचारप्रसारपरं सङ्कल्पं जनाः स्वीकृतवन्तः। गुरुकुलच्छात्राः पथसञ्चलनादिषु सम्मिलिताः अभवन्। विविधप्रतियोगिताः, व्याख्यानानि च एतदवसरे अधिभारतं समायोजितं गतानि। सम्पूर्णे अपि देशे सोत्साहं सश्रद्धं च आचर्यमाणः श्रीकृष्ण जन्माष्टमी महोत्सवः। मथुरास्थिते श्रीकृष्णमन्दिरे लक्षशः श्रद्धालवः भगवतः श्रीकृष्णस्य अर्चनार्थम् एकत्रिताः। सिन्दूराभियानं समाश्रित्य अलङ्कृतं जातं श्रीकृष्ण जन्मभूमि मन्दिरम्।
प्रवाहि वार्तानां समानन्तरं वार्तावल्याः केन्द्रजप्रभागे अधुना समयः अस्ति आसन्नः वृत्तप्रस्तुतेः। वार्तावल्याः एतस्मिन् च अंके वृत्तमस्ति राष्ट्रभक्तिभावभरितम्। भारतीयपरम्परायां राष्ट्रस्य किञ्च देशभक्तेः स्वरूपं कथमस्ति वर्णितं, किञ्च भवति तस्याः माहात्म्यम्, आयान्तु अवलोकयामः अत्र। न भारत समं वर्षं पृथिव्यामस्ति भोद्विजाः। सुविस्तृता सुविशाला सुसमृद्धा सुमनोहरा हि अस्ति जम्बूद्वीपस्था अध्यात्मभूमिः, ज्ञानभूमिः, स्वर्गभूमिः, वीरभूमिः अथ मातृभूमिः भारतभूमिः। यस्याः सगर्वं गौरवगानं सनातनग्रन्थेषु सर्वत्रैव अस्ति समवेतस्वरेण समुपवर्णितम्। भूमिसूक्तराष्ट्राभिवर्धनसूक्तादिभिः संभृताः वेदमन्त्राः यत्र सुरक्षितां राष्ट्रकल्याणप्रदां योगक्षेमसम्पन्नां वन्दनीयां भारतभूमिं सुवर्णयन्ति, तत्रैव माता भूमिः पुत्रोऽहं पृथिव्याः, उत्तिष्ठत जाग्रत अग्निमिच्छध्वं भारताः इत्यादिभिः मन्त्रोद्घोषैः समन्विताः वेदाः भारतभूमिं प्रति श्रद्धा भक्तिभावं, कर्तव्यभावं, समर्पणभावमपि साधिकारं समुपदिशन्ति। सहैव एते ग्रन्थाः वसुधैव कुटुम्बकमिति भावैः राष्ट्रकल्याणप्रदं राष्ट्रैक्यं च प्रतिपादयन्ति। वन्दे वन्दे वन्दे। पुराणेषु बहुधा प्रकीर्तिते भारतवर्षमाहात्म्ये सर्वतोदृशा समृद्धस्य भारतदेशस्य अथ भारते समुत्पन्नानां पुण्यभागिनां तेषां देशभक्तिबोधस्य च अस्ति सप्रमाणं समुल्लेखः। गायन्ति देवाः किल गीतकानि धन्यास्तु ते भारतभूमिभागे, स्वर्गापवर्गास्पदमार्गभूते भवन्ति भूयः पुरुषाः सुरत्वात्। महेन्द्रो मलयविन्ध्यादिभिः पर्वतैः समाच्छादितायां शतद्रु नर्मदा गोदावरीत्यादिभिः नदीभिः औषधि वनस्पत्यादिभिः च सम्पन्नायां हि वीरभोग्यायाम् एतस्यां वसुन्धरायाम् आदिकालतः एव राष्ट्ररक्षायै यज्ञयुद्धवाणिज्यादिकर्माणि वेदोक्तव्यवस्थानुगुणं भक्तिसमर्पणभावेन समाचरन्ति स्म भारताः। वेदमन्त्राः भवन्तु, पुराणग्रन्थाः वा, प्राचीनेतिहासग्रन्थाः भवन्तु, अभिनवाः काव्यग्रन्थाः वा, सर्वे एव भारतीयसंस्कृतिसम्बोधकाः ग्रन्थाः वस्तुतः भारतगौरवगानपुरस्सरं राष्ट्रस्य सकलविधां समृद्धिं, सुरक्षाम्, ऐक्यं च कामयन्ते। अथ राष्ट्रं प्रति सन्ततं सन्ततिजागृतिं सङ्कल्पयन्तः वेदमन्त्राः सविशेषं सम्प्रार्थयन्ते। वयं राष्ट्रे जाग्रियाम पुरोहिताः इति। लता वसिष्ठः, वार्तावलीवृत्तं, डीडी न्यूज़। जयतु जयतु संस्कृतं, जयतु जयतु भारतम्। राष्ट्रभक्ति वैभवम् अभिज्ञाय सम्प्रति संस्कृत वैभवं सविस्तरं ज्ञातुं प्रविशामः तृतीया प्रभागे। दर्शकाः जानन्ति एव भवन्तः यत् एतस्मिन् प्रभागे अतिथिना सह संस्कृत सम्बद्धं संवादं प्रसारयामः वयम्। एतस्मिन् च अंके सावधानाः भूत्वा भवन्तः अष्टावधानकर्तारं युवविद्वांसम् अवलोकयन्तु, अथ जानन्तु संस्कृतशास्त्राणां वैभवम् एतेन संवादमाध्यमेन।
वार्तावली वीक्षकेभ्यः नमः। अद्य साक्षात्कारक्रमे तावत् विशिष्टः कश्चन युवा प्रत्युत्पन्नमतिः अष्टावधानी डॉक्टर उमा महेश्वरः अस्मत्समक्षम् उपस्थितः। तावत् उमा महेश्वर भवते तत्र नमः अथ स्वागतं च अस्तु वार्तावल्याम्। आदौ अहं तत्र ज्ञातुकामः दर्शकान् च ज्ञापयितुकामः यत् अवधानं किं नाम अवधानस्वरूपं संस्कृतानुसारेण किम्? अवधानम्, अष्टावधानं, शतावधानम् एतादृशाः शब्दाः अत्यन्तं परिचिताः भवन्ति। अवधानम् इत्यत्र अव इत्युपसर्गपूर्वक डुधाय् धारणपोषणयोः इति धातोः तत्र ल्युटि अवधानमिति रूपं सिद्ध्यति इति शाब्दिकी व्युत्पत्तिः। अवधानम् इत्युक्ते चित्तस्य एकाग्रस्थितिः अवधानं। वामनः कथयति चित्तैकाग्र्यम् अवधानमिति। एकस्मिन् काले चित्तस्य एकाग्रस्थितिः तस्य स्थितेः सम्पादनम् अवधानमित्युच्यते। तादृश अवधानानि बहुविधानि भवितुमर्हन्ति। प्रज्ञावधानम् एवं स्मृतिकेन्द्रितम् अवधानम् एवमेव तस्य धारणावधानम् इत्यपि वदन्ति। अनन्तरं प्रतिभावधानम् इत्यपि उच्यते। प्रज्ञावधानम् इत्युक्ते गणितादिक्षेत्रेषु अत्यन्तं प्रत्युत्पन्नमत्या यदुत्तरं प्रतिपाद्यते तस्य आकलनं यदुत्तरं प्रतिपाद्यते तस्य प्रज्ञावधानम् इत्युच्यते। अनन्तरं श्लोकादीनां ग्रन्थानां क्रमेण व्युत्क्रमेण अनुलोमक्रमेण विलोमक्रमेण यत्किमपि धारया कथ्यते तत्र धारणावधानम् अथवा स्मृतिकेन्द्रितम् अवधानमिति उच्यते। एवमेव प्रतिभावधानम् इत्युक्ते प्रच्छकेन निर्दिष्टं वस्तु किञ्च वृत्तं समुपाश्रित्य यत् पद्यं कथ्यते आशु तत्रैव अभिनवविन्यासाः प्रदर्श्यन्ते तस्य प्रतिभावधानमिति उच्यते। एवम् अवधानस्य त्रैविध्यम् अस्माभिः विलोक्यते। विशेषतः साहित्यावधानं केन्द्रीकृत्य साम्प्रतं किञ्चित् परिचयः प्रस्तूयते। एवम् अवधानस्य परिचयः। अष्टावधानी भवान्, तर्हि अष्टावधानित्वं कथं व्याख्याति? नाम भवान् वस्तुतः प्रसिद्धः शब्दः, तथापि भवान् यदि अस्मदीय दर्शकान् ज्ञापयेत् गिरा सरलया वाचा, तर्हि कथं तत्र उद्बोधयेत् यत् अष्टावधानम् इति? अष्ट इति शब्दः एव तत्र व्याख्याति। अष्टसङ्ख्याकप्रच्छकाः तत्र भवन्ति इति तदभिज्ञैः ज्ञायते। अष्टजनाः प्रच्छकाः भवन्ति, पुनः अवधानक्रिया प्रवर्त्यते इति स्वरूपं यस्यां कलायां भवति सा कला भवति अष्टावधानमिति कला। एवमेव 10 जनाः भवन्ति चेत् दशावधानं, 10 प्रच्छकाः, 10 अङ्गानि भवन्ति चेत् दशावधानमिति तस्य नाम। एवमेव तत्र द्विगुणिता अष्टावधानं, त्रिगुणिता अष्टावधानम् इत्येवं क्रमाः अपि सन्ति। एवं शतावधानम् इत्यपि शब्दः प्रसिद्धः। किञ्च शतावधानिनः अपि सन्ति। पूज्यः शतावधानी डॉक्टर आर् गणेशमहाभागाः, दुर्बलप्रभाकरशर्माणः एतादृशाः ज्येष्ठाः सन्ति। अत्र तत्र शतावधानम् इत्यत्र 100 अङ्गानि एव भवन्ति अथवा 100 प्रच्छकाः भवन्ति तदङ्गप्रवर्तकाः। अतः शतावधानम्। एवं सहस्रावधानम् इत्यपि शब्दः प्रसिद्ध्यति। किञ्च परम्परायां वर्तते। केचन सहस्रावधानिनः अपि सन्ति। अत्र अष्टावधानम् इत्यत्र 8 जनाः 8 विषयेषु नानाविधप्रश्नान् तत्र कुर्वन्ति। तत्र द्वित्राणि अङ्गानि व्युत्पत्तिकेन्द्रितानि भवन्ति। कश्चन तत्र एवम् अङ्गानि भवन्ति। निषिद्धाक्षरी, समस्यापूरणं, दत्तपदी, सामान्यतः उद्दिष्टाक्षरी अथवा चित्रकाव्यम् एवम् अङ्गानि। एवम् अन्ते अत्र संख्याबन्धः, अप्रस्तुतप्रसङ्गः, आशुकाव्यं, काव्यवाचनम् एवम् अङ्गानि भवन्ति। श्लाघ्यम् एतत् अवधानं। नाम ईदृशम् अवधानं नूनं प्रशंसनीयमस्ति। परन्तु साधारणतः नाम यथा अवगम्यते यत् 8 विषयेषु नाम सकृत् युगपदेव अवधानं नाम तदा अष्टावधानम् इति। युगपदेव अन्येषु विषयेषु यथा तत्र नाम तत्र क्षिपणं जातं, केनचित् किमपि उक्तं, केनचित् तत्र तर्जितम्, एवं सर्वं सकृदेव यदि स्यात् युगपदेव स्यात् नाम युगपदेव स्यात् तर्हि तस्य अवधानं तदा भवितुमर्हति। तदपि अर्थः सोऽपि अर्थः स्यात्। एवमेवम् आम्। आर्यभवत् प्रश्नः अत्यन्तं स्पष्टः किञ्च सुन्दरश्च। अत्र अष्टावधानम् इत्यत्र एककालावच्छेदेन नाना अङ्गानि सः निर्वोढुं शक्नोति। तन्नाम एकस्मिन्नेव क्षणे सर्वमपि उत्तरं दातुं शक्यते इति नार्थः। इदं तत्र वैज्ञानिकतया अपि सत्यम्। एकक्षणावच्छेदेन वस्तुद्वयं
एकत्र स्थातुं नार्हति. टू थिङ्ग्स् केनाट् आक्युपै सेम् प्लेस् अट् सेम् टैम् इत्येव उच्यते विज्ञानतत्त्वाधारेणापि. मम प्रश्नः एतत् सम्बद्धः एव पुनरपि. यथा अक्ष्णोः विचलनमस्ति, मुखे स्मयः अस्ति, ललाटे स्वेदः अस्ति, सर्वं यदा एकत्र एव दृष्टिगतं भवति तदा धृत्य एकस्मिन्नेव समये कश्चित् वदेत् भवता सर्वम् एतत् दृष्टम्, अधुना एकैकशः एकवारं सर्वं न उत्तरयितुं शक्यते, परन्तु एकैकशः इदानीम् एतस्मिन् विषये भवान् करोतु. एवं न यत् तत्र दत्तपदी अस्ति, नाम क्रमः दत्तपदी इत्यस्य अस्ति, पुनरपि क्रमः अग्रिमस्य क्रमस्य खण्डस्य वा अस्ति, एवं न. यदि एवं स्यात् तर्हि मन्ये अष्टावधानिस्वरूपं यदस्ति तद् इतोपि नाम प्रसिद्धं स्यात्. अन्ये ये आधुनिकाः ये जनाः ये संस्कृते तथा न स्निह्यन्ति तेपि अधिकमुग्धाः भवेयुः, न एवम्? आहत्य इदं सत्यं, परन्तु तद् घण्टात्रयात्मके काले तत्र पूर्णतः तानि अङ्गानि समाश्रित्य प्रवृत्तान् प्रश्नान् सर्वान् सः समाधातुं शक्नोति. किञ्च अग्रिम आवर्तप्रवेशकाले धारया पूर्वमुक्तं सः स्मृत्वा कथयति. भावप्रतिस्पन्दः एकविधः, बुद्धिप्रतिस्पन्दः अपरविधः इत्येवं भवितुमर्हति. अतः अत्र अवधानमिति मनसः किञ्च बुद्धेः अत्यन्तं स्थैर्यमिति वक्तुं शक्यं. वस्तुतः अष्टावधानी भवान्, ततः पूर्वं शोधोपाधिः अपि अर्जितः. तत्र कः शोधविषयः? मम शोधविषयस्तावत् संस्कृतरूपकस्थानां वाचोयुक्तीनां व्याकरणदृष्ट्या विमर्शः इति शोधविषयः. वाचोयुक्तिः मम अध्ययनविषयः तत्र. एवं तर्हि वाचोयुक्तिविषये सोदाहरणं निरूपयतु. उत्तमम्. इदानीं कूपमण्डूकः अथवा गेहेशूरः अथवा चषकचुम्बनमात्रपरः अथवा कोमे द्वितीयां जिह्वाम् इच्छति अथवा रामबाणः, सुग्रीवाज्ञा, भगीरथप्रयत्नः, एवं भीष्मप्रतिज्ञा, बहुविधाः शब्दाः सन्ति. इमे शब्दाः नितान्तं संस्कृत्या समुत्पन्नाः, भाषया सामाजिकस्थित्या वा व्यवहारपथम् आश्रिताः. उदाहरणार्थं कूपमण्डूकः इति शब्दः स्वीक्रियताम्. तत्र कूपमण्डूकः इत्युक्ते लोकज्ञानशून्यः इत्यर्थः. तस्य केवलम् एकत्रैव किञ्चिदिव गतिरस्ति, लोकज्ञानं तस्य नास्ति इति तात्पर्यं. कूपे विद्यमानस्य मण्डूकस्य प्रकाशदर्शनं सर्वं कदा वा जायते न वा? तर्हि लोकज्ञानशून्यः इत्येव शब्दः वक्तुं शक्यः, परन्तु कूपमण्डूकः इति शब्दः किमर्थं प्रयुज्यते? एवं लाक्षणिकः शब्दः, लाक्षणिकः व्यवहारः भवति. लोकाः एवमेव प्रवर्तन्ते, अतः एवं प्रयोक्तुम् इच्छन्ति. अग्निर्माणवकः, सिंहो माणवकः, एवं तत्र रीतिरपि शास्त्रेषु दृश्यते. वाचि निपुणः यः स एव वाचोयुक्तिपटुर्वाग्मी इत्येव अमरकोशः. वाचि निपुणः, वाग्दर्शितपथे निपुणः इति शब्दकल्पद्रुमः व्याख्याति. एवमेव वाचः एव कश्चन प्रकारः भवति. लोके जनस्य यथा जीवनं भवति तद्वत् भाषायाः अपि किमपि जीवनं भवति. तज्जीवनकाले वागेव कञ्चन पन्थानम् अन्विष्यति. सः पन्थाः एव वाचः पन्थाः. तत्र यः विशिष्टाः स्वारस्यांशाः वाचा मृग्यन्ते, तत्र पदानि निष्पद्यन्ते, तादृशपदानि एव वाचयुक्तयः. सत्यं. तर्हि वाचः प्रसङ्गः साम्प्रतं भाषायाः प्रसङ्गः, अत एव सम्बद्धः प्रश्नः यत् भाषायाः स्वरूपं नाम संस्कृतस्य विशेषतः नाम साम्प्रतं द्विधा मन्यमानमस्ति. नाम सरलं संस्कृतं, नाम सुन्दरं संस्कृतं, प्रौढसंस्कृतं वा प्रौढतरं वा ततः अन्यदपि भवितुम् अर्हति, परन्तु साधारणतः द्विधा. तर्हि वाचोयुक्त्यर्थं नाम भाषायाः सौन्दर्यार्थं किं किं तत्र स्वीकर्तुं शक्येत? यतः आधुनिकाः ये सन्ति ते नाम सरलं तु व्यवहर्तुं सिद्धाः, परन्तु सुन्दरं प्रयोक्तुम् इच्छन्ति, परन्तु न झटिति ते विज्ञाः भवन्ति. शिबिरादीनां मुखेन यः शिक्षणक्रमः प्रवर्तते तत्र वा कश्चन स्तरः अस्माभिः प्राप्यते, परन्तु तदुत्तरवर्तिस्तरेषु अवश्यं परिश्रमः करणीयः. वस्तुतः साहित्यभूषिता वाणी अपि अत्र सुन्दरी यथा भवति, तद्वदेव सिद्धाशैली, भाषायाः सिद्धव्यवहारक्रमः कश्चन यदि ज्ञातव्यः, अवश्यं श्रीमद्वाल्मीकिरामायणं, पञ्चतन्त्रग्रन्थः अथवा हितोपदेशग्रन्थः, कथासाहित्यं वा अथवा अर्थशास्त्रादिग्रन्थाः, अभिजातवाङ्मयम् अवश्यम् अस्माभिः उपासनीयं. तत्रैव नाम अध्येतव्यं, बहुधा परिशीलनीयं, प्रयोगाः आकलनीयाः.
तदैव भाषायाः कश्चन स्वारस्यविशेषः भाषायाः धर्मविशेषः विज्ञायते तदा अस्माभिः सुन्दरी काचन भाषा प्रयोक्तुं शक्यते इति अत्र अभिप्रायः। बहुशः धन्यवादाः। मन्ये साम्प्रतम् अस्मदीयाः येऽपि दर्शकाः ते अष्टावधानविषये ज्ञातवन्तः, विशिष्य अथ वाचोयुक्तीनां प्रयोगवैलक्षण्यविषये ज्ञातवन्तः, भाषायाः नाम भूषणं नाम किं भवितुमर्हति, भाषायां गाम्भीर्यं भाषायाः सौन्दर्यं कथमाप्तुं शक्यते, एतत् सर्वं नाम अस्मदीयाः दर्शकाः ज्ञातवन्तः, संस्कृतानुरागिणः ज्ञातवन्तः। तदर्थमहं दर्शकपक्षतः अथ वार्तावलिगणपक्षतः अपि विशिष्य भवते धन्यवादान् समर्पयामि। नमो नमः। धन्योऽस्मि। जियात् गीर्वाण भारती। शोभनः संवादक्रमः। अवधानपरम्परा एषा संस्कृतज्ञेभ्यः अस्ति रिक्तभूता। एतस्याः विधायाः संरक्षणं प्रदर्शनं च भारतीयज्ञानपरम्परायाः वैभवं विज्ञापयति। नूनमेव दर्शकाः अधुना कार्यक्रमशृङ्खलायां क्रमः अस्ति संस्कृतसङ्गीतनिर्झर्याः प्रस्तुतेः। स्वातन्त्र्यदिनानुषङ्गेण च एतस्मिन् अङ्के प्रस्तुमः माधवी मधुकरस्वरेण गीतं वन्दे मातरम् इति राष्ट्रगीतम्। उत्तमा सुमधुरा च प्रस्तुतिः। अवश्यं भवन्तः सर्वे अपि प्रस्तुतिम् इमाम् अवलोक्य राष्ट्रभक्तिभावभरिताः स्युः। एषः राष्ट्रभक्तिभावः अहर्निशं प्रत्येकस्मिन् भारतीये प्रकाशितः स्यात्। राष्ट्रेण सह संस्कृतसेवाभावमपि जनेषु विलसतात्। एतादृशाः कामाः विज्ञापयन्तः भवतः सर्वानपि स्वप्रतिक्रियाप्रेषणार्थं विनिवेदयामः। आगामिनः अङ्कस्य सज्जतायै च गमनानुमतिं प्रार्थयामहे। तावत् वृष्टिकाले आत्मनः, परिवारस्य, समाजस्य च संरक्षणार्थं कृतसङ्कल्पाः भवामः। आगामिनि अङ्के च पुनः मिलिष्यामः। नमो नमः।